मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं संकर्षणाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं मदोक्षजाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः जनार्दनाय नोपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः सुब्रह्मण्यधूपमाग्रापयामि दीपं सन्दर्शयामि उद्दीप्यस्पजातवेदो भग्नन्निर्ति मम पशुकृष्टमह्यमावह जीवनं च दिशो दशाद्धुपदीपान्तरं शुद्धा आचमनं समर्पयामि नारिकेलफलान् निवेदयामि फलं प्रोक्ष्या प्रशिच्या शोषण मध्ये मध्ये पानीयं समर्पयामि उत्तरापोषणं समर्पयामि हस्तो च प्रक्षालयामि पादो च प्रक्षाल हिरण्यपात्रं मधो पूर्णं ददाति मधव्योऽसानीति एकदा ब्रह्मणमुपहरति एकदेव यजमान आजुस्तेजो ददाति ఏడుగుండలవాడ వెంకటరమణ గోవింద స్వామినః విశ్వభూతాని త్రిపాదస్య అమృతం దివి త్రిపాదోర్ధ్వ ఉదయత్ పురుషః పాదోస్యేహ భవత్ పునః తతో విశ్వం వ్యక్రామత్సాశనానశనే అభి తస్మాద్ విరాలజాయత విరాజో అధిపురుషః सजातो अत्यरिच्छदपश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीदाद्यं ग्रीष्म इद्भश्चरद्धभिः तैयज्ञन् बर्हिः चिप्रौक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्दसाध्या ऋषयश्चये तस्माद्यज्ञात् सर्वहुतः संभृतं पुरुषदाद्यं पशून्तांश्चक्रे वाजव्यानारण्यान् ग्राम्याश्चये तस्माद्यज्ञात् सर्वहुतरुतः सामानि जग्निरे छन्दांसि जग्निरे तस्मादजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादतः गावो हजग्निरे तस्माज्जाता अजावयाः यत्पुरुषं विदधुक्कदुधाव्यकल्पयन् मुखङ्गिमस्य गौ बाहुका ऊरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरो तदस्क यद्वैष्कपद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिरदशस्त्रोत्रात् तथा लोकान् अकल्पयन् सप्तास्यासन्वरिधयस्त्रिसप्तसमिधः कृताः देवायज्ञन्धन्वानाः अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानस्तजन्त यत्र पूर्वे साध्याः सन्ति देवाः हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनुपगामिनीं यस्याः सोमा या ते धामानि दिव्या पृथिव्या या पर्वतेष्वोषधेष्वप्सु तेभिर्नो विश्वैः सुमना अहेनन्नादन्नो वृधे भव सोमगीर्भिष्ट्वा वयं वर्धयामो वचो विदाः सुमृलीको नाविषा गयस्फानो अमेवः वसुवित्पुष्ट्यवर्धनः सुमित्रस्व मनोभव सोमरारन्धिनो हृदिगावो नजपथेष्व मर्य इव स्व ओक्ये यत्सोमदख्येतवरारणदेवमर्त्याः तन्दक्षस्तदते कविः हृष्कानो अभिजस्ते स्वमनिपाह्यं सः सखा जुष
याते धामानि हविषा यजन्ति ताते विश्वा परिभोरस्तु यज्ञम् गयस्फानप्रतन्नस्तु वीरो वीरः प्रतरा सोमदर्जान हरेषु जां शिक्षुतिं दुष्टवसं जयन्तं तामनुपदेम सोम त्वमिमा औषधे सोम विश्वास्तमप अजनयस्तङ्गाः तमातदन्धोर्वा अन्तरिक्षं ज्योतिषा मितमो ववर्धा देवेन नो मनसा देव सोमरायो भागं सहसा वन्नभिजध्य मात्तातनदेजुषे वीर्यस्को भयेभ्यः पृथगित्सा गविष्टौ एता उद्या उजतः केतुमकृतपूर्वे अर्धे रजसो भानुमन्ददे निष्कृण्वाना आयुधानेव दुर्भवः प्रतिगावो ऋषीर्यन्ति मातरः उदगप्तन्नरुणाभानवोऽतुधा श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैष्टपूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् स्वर्णगिरिवास गोविन्द కాలింది वसो रुद्रापुरमन्तो वृधन्ता दशस्य तन्नो वृषणामभिष्टौ दस्त्राहयद्रेग्नौ जथ्यो वां प्रयत्सस्त्राधे अकवाभिरोति को वान्दाचत्सुमतये चिदस्य वसो जद्धेधे नमसा पदे गोः जिगृतमस्मै रेवतेः पुरन्धे कामप्रेणेव मनसा चरन्ता युक्तो हयद्गान्तौग्राय पेरुरमिमध्ये अत्नसोधाय वज्रः उपवामवश्चरणं गमेयं शूरो नाक्ष्मपदयद्भिरेवैः उपस्तुतरो जध्यमरुष्केन्मामिमे पतत्रिणी विदुग्धा मामे धोदशतयश्चिदोधा प्रयत्वां बद्धस्मनिखालदीक्षां नमागरन्नद्यो मातृतमादासाय देव सुसमुग्धमबाधुः शिरो यदस्य प्रेतना विदक्षत् स्वयं दासौरो अंसावविग्धा दीर्घतमामामतेजो चतुर्वान्